अन्नदान सहस्रेषु सहस्रूपनयनं तथा एकदैवं शिवार्पणम् बिल्वस्तोत्रमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकदैवं शिवार्पणम् क्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकदैवं पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या च आयुतं शिवपूजनं कृतं नाम सहस्रेण काशीक्षेत्रनिवासं च कालभैरवं शिवार्पणम् अन्नदान सहस्रेषु सहस्रो करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या महादानं तिलपर्वतकूटयः काञ्चनं शीलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वराः नक्तं भोष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकानि च सन्धानम् एकबिल्वं शिवार्पणम् अखण्डहस्तापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनं तथा अनेकजन्म पापानि एकबिल्वं शिवार्पणम् बिल्वस्तोत्रमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं तथा अनेकजन्म पापानि एकबिल्वं शिवार्पणम् बिल्वस्तोत्रमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमर्पणम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनं तथा अनेकजन्म पापानि एकबिल्वं शिवार्पणम् बिल्वस्तोत्रमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्
మంగళం త్రిగుణాకారం త్రినేత్రం చక్రియాయుధం త్రిజన్మ పాపసం. Chill and watch Rana season 2. सहस्रेण एकदेवं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकदेवं शिवार्पणम् साधग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रश्च एकदेवं शिवार्पणम् तन्विकोटि सहस्रेषु अश्वमेधशतकृतौ कोटिकन्यामहादानम् एकदेवं शिवार्पणम् ग्रीवाणां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकदेवं शिवार्पणम् सहस्रवेद